यस्यान्तन्नादिवृद्ध्यं न हि करचरणं नाम गोत्रं न सूत्रं नो जातिर्नैव वर्णो न भवति पुरुषो नो नपुंसं न च स्त्री नाकारं नो विकारं न हि जनिमरणं नास्ति पुण्यं न पापं तत्त्वं नो तत्त्वमेकं सहजसमरसं सद्गुरुं तन्नमामि। लक्ष्योर्भ्रष्टसमस्तदुर्गमजनं सन्मार्गमार्गे नयन् सुस्पष्टामृततत्त्वपूरितविराः सर्वस्य संशोधक नानाभावविचित्रजीवितरसान् बोधयन् सर्वद ब्रह्मानन्दसुखादेशिभगवन् अध्यात्ममूर्तये नमः। योऽन्तःप्रविश्य मम वाचमिमां प्रसुप्तं सञ्जीवयति किल शक्तिधरः स्वधाम्नः अन्यांश्च हस्तचरणश्रवणत्वगानि प्राणान् नमो भगवते पुरुषाय तुभ्यम्। वागीशद्यासु मनसः सर्वार्थानामुपक्रमे यन्नत्वा कृतकृत्याः स्युः तन्नमामि गजाननम्। दोर्भिर्युक्ता चतुर्भिः स्फटिकमणिमयीमक्षमालां दधानं हस्तेनैकेन पद्मं सितमविचुषुकं पुस्तकं चापरेण भासमानकुन्देन्दुशङ्खस्फटिकमणिनिभा भासमानः समानः सा मे वाग्देवदेयं निवसतु वदने सर्वदा सुप्रसन्ना। वेदाम्बरं करविराजितचक्रशङ्खगौमोदकी सरसिजं करुणासमुद्रं राधासहायमधिसुन्दरमन्तहासं वादनालयेशमनिशं हृदि भावयामि। पवनतनयचेतः पङ्कजार्कं मुनीन्द्रये अनुदिनमनसेव्यं कोमलं श्यामलाङ्गं दिनकरकुलदीपं जानकी भद्रराशिं कथदशकचापं नौमि विल्वाद्रिनाथम्। आत्मात्वं गिरिजामतिं सहजनाप्राणशरीरं गृहं पूजन्ते विषयोपभोगरचनानिद्रासमाधिस्थितिः सञ्जारपदयप्रदक्षिणविधि स्तोत्राणि सर्वागिरो यद्यत्कर्म करोमि तत्कृतकिलं शम्भो तवाराधनम्। जन्माद्यस्य तन्मयादितरतश्चार्थेषु विज्ञस्वराः तेने ब्रह्महृदाय आदिकवये मुह्यन्ति यत्सूरयः तेजो वारिमृतं यथा विनिमयो यत्र सद्गो मृषा धाम्ना स्वेन सदा निरस्तभुवगं सत्यं परं धीमहि। धर्मप्रोक्षितकैतवोत्तरपरमो सदा वेद्यं वास्तववस्तु शिवदं भावत्रयोन्मोहनम्। श्रीमद्भागवते महामृगते किं वा वरेरीश्वर सद्यो हृद्यवरुध्यते तरुतिभिः शुश्रूषुभिस्तत्क्षणाल् निगमकल्पतरोद्गलितं फलं सुगमुखादमृतद्रवसंयुतं पिबत भागवतं रसमालयं मुहुरहो रसिकाः भुवि भावुकाः। यं प्रवचन्दमनुपेदकृत्यं द्वैवायनो विरहकादरहाजुहाव पुत्रेति तन्मयदयाधरवोऽभिनेतु तं सर्वभूतहृदयं मुनिमानतोऽस्मि। यस्वानुभावमखिलश्रुतिसारमेकम् अध्यात्मदीपमदितितीर्षदां तमोऽन्धं संसारिणां करुणयाः पुराणगुह्यं तं व्याससूनुमुपयामि गुरुं मुनीनाम्। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। मूकं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम्।
मदशिखण्डिशिखण्डविभूषणं मदनमन्थरमुग्धमुखं कुजं व्रजवधूनयनाञ्जलरञ्जितं विजयदां मम वाङ्मयजीवितम् बालाय नीलवपुषे नवकिङ्गिणीगजालाभिरामजखनाय दिगम्बराय शार्दूलदिव्यनखभूषणभूषिताय नन्दवल्मजाय नवनीतमुषे नमस्ते मज्जन्मनफलमिदं मधुवैरभारे मल्प्रार्थनीयमहनीयगुणालयेष तुल्भृत्यभृत्यपरिचारकभृत्यभृत्यभृत्यस्य भृत्य इति मां स्मर लोकनाथ वंशे विभूषितकरं नवनीरजाम्भल् पीताम्बरादधरबिम्बफलाधरोष्ठल् पूर्णेन्दु सुन्दरमुखादरविन्दनेत्राल् कृष्णाल् परं किमपि तत्त्वम् अहं न जाने कृष्णाल् परं किमपि तत्त्वम् अहं न जाने कृष्णाल् परं किमपि तत्त्वम् अहं न जाने